क्षेमं वाप्नोति सततं जाप तत्परा सिद्धष्टनादिनी वस्तूनि सकलन्यापि एतेन स्तुवन्ता देवी स्रोतमात्रेण संसिद्ध्यति न मन्त्रं न सद्यं तत्र न किञ्चिदं विद्यते विना जापेन सिद्ध्यते सर्वष्टनादिकं संग्राम्यपि सिद्ध्यन्ति लोकसंकामी महारा कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् अस्तु दैवै चण्डिकायस्तु तक्तं गुप्तं चकारत समापृतं च पुनस्य तानु यथावनियन्त्रां श्वस्ति क्षेमं वाप्नोति सर्वमेवं न संशया कृष्णायां चतुर्दशाम्यां समाहिता ददाति प्रतिगृह्णाति नानतैषा प्रसीदति इत्यं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विधायिना नित्यं जपति सर्वस्फुटं ससिदा सकनाथोऽस्मि गन्धर्वो जायते नरा न चैवाप्तस्य भयं क्वापि जायते नाप्नि मृत्युवंशं याति मृत्यो मोक्षमाप्नुयात् ज्ञात्वा प्रभावमृत्युमिति न कुर्वन्तो विनश्यन्ति ततो ज्ञात्वैतं पन्विदं प्रभावेत बुधे सौभाग्यादि यत् किञ्चित् दृश्यन्ते लल्लाजने तत् सर्वत्र प्रसादेन तेन जातमिदं शुभं सनेयस्तु जाप्यमाने अस्मिन् सोते सम्पत्ति रुचिके भवेत् वे संग्रापि ततः प्रभावमेव ततः यस्मिन् प्रसादेन सौभाग्यमय लोक सम्पदा शत्रुहानि परो मोक्ष्यस्तु तान्निर्जनः जी खाली है दबा हो गए।